पूज्याय देवाय सर्वभौमग्रहारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम् श्रीगन्धप्रेमपुत्राय गौरीवामाङ्गवासिने ग्रन्थरूपयुक्ताय श्रीगणेशाय मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं देवदेवाय विघ्नहन्त्रेस्तु मङ्गलं महागणपतये नमः कर्पूरज्योतिः य एवं वेद लोकामायतनं वेद आयतनवान् भवति वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि मूलमन्त्रं यथाशक्तिं च विद्वान् वरदहस्तेन समर्प्य प्रार्थ्य ॐ मुदाकरत्तमोदकं सदा विमुक्तिसाधकं कलाधरावदंशकं विलासिलोकरक्षकम् अनायकै गणायकं विनाशिदेवदैत्यकं नताशुभसुनाशकं नमामि तं विनायकम्